Hare Krishna. We are learning Bhaja Govindam. We have completed verse number 31. Today we will take up verse 32. All of you repeat after me. Mudaha मूढः Kaschana कश्चन VaiyakaranO वैयाकरणो Dukrunkarana डुकृङ्करण Adhyayana. अध्ययन Actually, अध्ययन होना चाहिए, इधर अध्ययन लिखा है। धुरिणः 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 श्रीमच्चङ्कर श्रीमच्छङ्कर can be broken as Srimat Shankara Shrimat Shankar Bhagavat Bhagavat Shishyaiः शिष्यैः Bodhita आसित आसीत् आसित ऐसा करके होगा। इंडिपेंडेंट ब्रेक करेंगे तो एक साथ बोलेंगे तो आसिचोदित करणः चोदितकरणः। Yes, we'll see the meaning of that. ये बीड्स ऐसे रखो। Thus, a foolish grammarian, lost in grammatical rules, was cleansed of his narrow vision and shown the right light by the students of the illustrious Srimad Sankaracharya. Let us learn this in the tune. Mooda kaschana vaiyakaranO मूढ कश्चन वैयाकरणो कश्चन वैयाकरणो डुकृङ्करणाध्ययन दुरिणः डुकृङ्करणाध्ययन दुरिणः श्रीमत्शङ्कर भगवत् शिष्यै Alternatively, we can join everything. Srimad Shankara Bhagavat Shishyai Bodhita Asit Chodita Karanaha Bodhita Asit Chodita Karanaha I think we went to the tune directly. Did we read independently prose mode? No, Prabhuji. No, Prabhuji. Okay, ये independent tune हो गया है, but we will go systematically again. Therefore, we made little mistakes. Mooda kaschana vaiyakaranO मूढ कश्चन वैयाकरणो कश्चन वैयाकरणो डुकृङ्करणाध्ययन धुरिणः डुकृङ्करणाध्ययन धुरिणः श्रीमच्छङ्कर भगवच्छिष्यै श्रीमच्छङ्कर भगवच्छिष्यै Just for information, you can break this further as Srimad Shankara Bhagavat Shishyai. That is also correct. Bodhita Asit बोधित आसिच्छोदित करणः। बोधित करणः। बोधित आसिच्छोदित करणः। बोधित करणः। अभी दो दो पार्ट। मूढ़ कश्चन वैयाकरणो डुकृन् करणाध्ययन दुरिणः। मूढ़ कश्चन वैयाकरणो डुकृन् करणाध्ययन दुरिणः। व्याकरणो करणाध्ययन दूरिणः। श्रीमच्छंकर भगवच्छिष्यै बोधित आसिच्छोदित करणः। श्रीमच्छङ्कर भगवत् करणः। श्रीमच्छंकर भगवच्छिष्यै बोधित आसिच्छोदित करणः। श्रीमच्छङ्कर भगवत् शिष्यै बोधित आशिकोदित करणः। पूरा श्लोक। मूढ़ कश्चन वैयाकरणो डुकृन् करणाध्ययन दुरिणः श्रीमच्छंकर भगवच्छिष्यै बोधित आसिच्छोदित करणः। करणो करणाध्ययन श्रीमच्छङ्कर भगवत् शिष्यै बोधित करणः। One more time. मूढ़ कश्चन वैयाकरणो डुकृन् करणाध्ययन धुरिणः श्रीमच्छंकर भगवच्छिष्यै बोधित आसिच्छोदित करणः। कश्चन वैयाकरणो दुःखकरणाध्ययन दूरिणः बोधितकरणः। अभी इसका ट्यून में 4 पार्ट में एक बार सिर्फ बोलेंगे, because we have said already earlier twice. मूढ़ कश्चन वैयाकरणो कश्चन वैयाकरणो डुकृन् करणाध्ययन धुरिणः श्रीमच्छंकर भगवच्छिष्यै श्रीमच्छङ्कर भगवत् बोधित आसिच्छोदित करणः। दो दो पार्ट एक साथ। मूढ़ कश्चन वैयाकरणो डुकृन् करणाध्ययन धुरिणः मूढ़ कश्चन वैयाकरणो डुकृन् करणाध्ययन धुरिणः श्रीमच्छंकर भगवच्छिष्यै बोधित आसिच्छोदित करणः। श्रीमच्छंकर भगवच्छिष्यै बोधित आसिच्छोदित करणः। श्रीमच्छङ्कर भगवत् पूरा श्लोक। मूढ़ कश्चन वैयाकरणो डुकृन् करणाध्ययन धुरिणः श्रीमच्छंकर भगवच्छिष्यै बोधित आसीच्छोदित करणः। कश्चन वैयाकरणो श्रीमद् शङ्कर भगवत् बोधितकरणः। मूढ कश्चन वैयाकरणो डुकृन् करणाध्ययन धुरिणः श्रीमच्छङ्कर भगवच्छिष्यै बोधित आसीच्छोदित करणः। करणो डुक्रन्करणाध्ययनधुरिणः शङ्कर बोधितकरणः। भज गोविन्दं भज गोविन्दं भज गोविन्दं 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 भज मूढमते। गोविन्दं भज मूढमते। Verse number 33. Bhaja Govindam Bhaja Govindam Bhaja Govindam Bhaja Govindam Govindam Bhaja Govindam Govindam Bhaja మూఢమతే మూఢమతే నామస్మరణ నామస్మరణ అన్యముపాయం అన్యముపాయం ఉపాయం నహి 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 పశ్యామో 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 భవతరణే. భవతరణే. Let us see the translation. Worship Govinda, worship Govinda, worship Govinda. O fool, other than chanting the Lord's name, there is no other way to cross the ocean of existence. Common substance of living has been told beautifully in the last verse. Bhaja Govindam, Bhaja Govindam, Bhaja Govindam Bhaja Govindam Govindam Bhaja Moodamate, Govindam Bhaja మూఢమతే Namasmaranad Anya Upayam నామస్మరణాన్యముపాయం Nahi Pashyamo Bhavatarane. నహి పశ్యామో భవతరణే. Bhaja Govindam Bhaja Govindam Govindam Bhaja మూఢమతే భజ గోవిందం గోవిందం భజ గోవిందం గోవిందం భజ మూఢమతే నామస్మరణాద్ అన్య ఉపాయం నహి పశ్యామో భవతరణే. నహి పశ్యామో భవతరణే. భజ గోవిందం భజ గోవిందం గోవిందం భజ మూఢమతే నామస్మరణాద్ అన్యం ఉపాయం నహి పశ్యామో భవతరణే. భజ గోవిందం భజ గోవిందం గోవిందం భజ మూఢమతే భవతరణే. నాహి పశ్యామో భవతరణే. Let us learn in the tune. Bhaja Govindam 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 Govindam Bhaja మూఢమతే గోవిందం భజ మూఢమతే గోవిందం భజ మూఢమతే గోవిందం భజ మూఢమతే నామ స్మరణాద్ అన్యముపాయం. नाम स्मरणाद् अन्यमुपायम्। नामस्मरणान्यमुपायम् नहि पश्यामो भवतरणे। नहि पश्यामो भवतरणे। नहि पश्यामो भवतरणे। नहि पश्यामो भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते। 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 नाम स्मरणाद् अन्यमुपायं नहि पश्यामो भवतरणे। नामस्मरणामन्यमुपायं नहि पश्यामो भवतरणे। नाम स्मरणाद् अन्यमुपायं नहि पश्यामो भवतरणे। नामस्मरणादन्यमुपायं नहि पश्यामो भवतरणे। पूरा श्लोक। भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते। नाम स्मरणाद् अन्यमुपायं नहि पश्यामो भवतरणे। भज भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते। नामस्मरणान्यमुपायं नहि पश्यामो भवतरणे। भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते। नाम स्मरणाद् अन्यमुपायं नहि पश्यामो भवतरणे। भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते। नामस्मरणामन्यमुपायं नहि पश्यामो भवतरणे। भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते। भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते। हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे कृष्ण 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 हरे हरे कृष्ण कृष्ण हरे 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 राम हरे राम हरे राम हरे राम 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 हरे हरे राम राम हरे हरे। हरे कृष्ण हरे कृष्ण।